माधवाय स्वाहा। गोविंदाय नमः। आचम्य प्राणाय स्वाहा। ओम केशवाय स्वाहा। नारायणाय स्वाहा। माधवाय स्वाहा। गोविंदाय नमः। ओम नमः। ओम सत्यम। ओम सत्यम। ओम सत्यम भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। वपो दैवी गायत्री छन्दा प्राणयोगः मलाक्षरपत्येतमठ्यः सुभद्रायः सुभद्रिकायः सह कुटुम्बानां सपरिवारः समेतस्यः गोत्रनवद्गोत्रनवदयस्य सर्वनवदयस्य मातरः सह कुटुम्बानां सपरिवार समेतस्य शीघ्रमेव सर्वदोष सर्वपीडा ऐश्वर्य अभिवृद्ध्यार्थे धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थं सिद्ध्यार्थं श्री पार्वती परमेश्वर शिष्यः श्री पार्वती परमेश्वर वृद्ध्यार्थं श्री महागणपति महागौरी स्वरूपिणी देवता शिष्यः श्री महागणपति महागौरी स्वरूपिणी देवता सर्वं श्रीधर्मशास्त्रदिव्य चरणारविन्दार्पितमस्वेदकलशोदक दरिद्रचूर्णदे पत्रपुष्पार्थे कुङ्कुमाचन्दनार्थे समर्पयामि। चूर्णलेपनार्थे समर्पयामि। कुङ्कुमार्थे समर्पयामि। मन्त्रमन्त्रं गंगे च यमुने चैव कृष्णा गोदावर्यो नर्मदे सिन्धु कावेरी तुंगभद्र च कृष्णवेणी च सप्त मलै सप्त समुद्रै आवाहित आसनाते श्रीमनो महागणपति महागौरी स्वरूपिणी श्री पार्वती परमेश्वर श्री लक्ष्मी नारायणी स्वरूपिणी श्री नमः गणपति भगवान् देवता श्री वल्ली देवा सेनार्थी सुब्रह्मण्येश्वर श्री धर्मशास्त्र पूर्ण पुष्कलांब समेत पाठ्यो समर्पयामि। कंठनाथनाभायतां समर्पयामि। हस्त्यो समर्पयामि। पाठ्यो वाद्यो समर्पयामि। मुखः समर्पयामि। शुद्धोदकस्नानाय महागौरी स्वरूपिण्ये नमः। यदि पञ्चामृतार्त्याप्यायतेः स्वासन्ते विश्वतावष्टियामि। दधिघृणं चक्रवासी तेजोसी तेजोदेः वसिन्द्रेण पवित्रेण वत्सो सूर्यास्मिः लज्जेनार्थे मधुवादमुपाशेः मदक्षान्तवः मधुभिन्नमदोषे मधुनार्थे समर्पयामि। स्वात्मनिर्णे इन्द्रात्मैवैवपुत्रेः समास्थानफलोदकान् पञ्चामृतस्नानार्थे समर्पयामि। शुद्धोदकस्नानात्मलकुतिगणि महागणाधिपतिरमशुद्धोदकार्थे प्रथमासेः तलङ्कस्तासेः नित्यं वास्महे तव वक्तारं तव श्रोतारं तव दातारं आदर्पणं निन्ने नमः। ॐ गणेशजन्ने नमः। ॐ कुमारजन्ने नमः। अक्षर ॐ कुमारजन्ने नमः। ॐ सकलहितायन्ने नमः। ॐ वेदरूपिण्ये नमः। ॐ स्वाहाय नमः। ॐ शुद्ध्याय नमः। ॐ निर्मल्याय नमः। ॐ శ్రీమన్మహాగణపతిః మహాగౌరీ స్వరూపిణ్యే నమః. ఇద్దరు అక్షతలు పట్టుకొని నమస్కారం. ఘంటానాదంచ ఘంట మోగించుకోవాలి. సర్వదేవతావనాథ ఘంటానాదం చావాయ నమః సమేత హరిహరం సంపూర్ణ అనుగ్రహ ప్రాప్త్యాతేః మండల దీక్షారాధనే కంకణాధరణాతేః సుమూర్తోస్తు నమస్కరం సమర్పయామి. మంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే దేవి గౌరీ నారాయణ నమోస్తే. కుంకుమ చందనలేపనాధరణార్థే సుమూర్తోస్తు కంకణాధరణార్థేః ఓం తత్పురుషాత్మయే గ్రంథాజమే తన్నోలంబోధ శ్రీ గురుభ్యో నమః. శ్రీ నమః సంపూర్ణాత్మ తస్మై శ్రీ గురవే నమః. శతమానం భూషితాయ మహాలక్ష్మీ స్వరూపిణీ నమః. సమర్పయామి. పాద్యో వాద్యోత్ర సమర్పయామి. శ్రీం సర్వం విష్ణు విష్ణు గంధార్తే సమర్పయామి. హరిద్రాచూర్ణలేపన కుంకుమం చంద్రం సర్వదామి కుంకుమార్తే సమర్పయామి. కుంకుమా చంద్రలేపనాయతే పారాయణ స్యాత్ గృహాయ శ్రీమాతృకే నమః. వర్ణాభిన్నే నమః. ఓం వికృతిన్నే నమః. ఓం విశారదాయ నమః. ఓం సకలైసుదాయిన్నే నమః. ओं वैकुण्ठनिवासिन्ये नमः। ओं मर्दनाशिरुण्ये नमः। ओं गंगाधरप्रमिन्ये नमः। ओं त्रैलोक्यमोह श्रीमातृ नमः। धूपमाग्रापयामि धूपोदकतन्त्रे दीपराक्षाय मुद्राभूषणाते नमस्कृं दक्षिणाते द्रव्यामि अस्य द्रव्यपाद्योपाद्यो द्रव्य नमस्कृं द्रव्य अक्षन्तक्षेत्रम् मुखे आचमान्यार्थे द्रव्यामि श्रीगणेशोदका गणेशाय गणपतिं गणपतेः कविर्गर्वाष्टवष्टवं ज्येष्ठराक्षं ब्रह्माणं ब्रह्मणास्वादं महागणाधिपतये नमः। सिद्धिबुद्धिवर्धनायकोऽभ्यो नमः। आवाहिताः आसनासनाभ्ये समर्पयामि अस्याः समर्पयामि आद्योपाद्यौ समर्पयामि मुख्यः आचमार्यार्थे समर्पयामि अलङ्कर्ताश्रीः नित्यं वाच्मिः अवक्तारं अवश्रोतारं अवदातारं अवशाद्योमानिवृणारं शुद्धोरकाते नमः। आप्यायते स्वास्ते ओं हरिकृन्द्रयामिः ओं शुभ्रसान्दवः मधुभिन्नमतोशिनिः मधूनाथे द्रव्यामिः स्वाद्वस्वादिनेः इन्द्रात्मैवैवेः बृहस्पतेः समास्थानः परोरकस्नानार्थे द्रव्यामिः या प्रवीर्यः कमलपुष्पाणि पुष्पाणि समास्थान परोरकार्थे ओं नमः शम्भवे च मयभवे च मयस्कराय च नमः शिवाय च भवाय च रुद्राय नीलकण्ठाय च मृत्युञ्जय श्रीमन्महागणकार्तेः सप्ताजलैः गङ्गे च यमुने चैव कृष्ण गोदावर्यो नर्मदे सिन्धु कावेरी तुङ्गभद्र च कृष्णवेणी च सप्त बलै सप्त समुद्रै महा गणपति कन्नमः गणपति भगवान् देवता श्रीधर्मशास्त्र सन्निधेन नारिकेल सप्त बलै स्नानार्थे नमस्करोमि च समर्पयामि। गजानन महाराज ओं भद्रं चन्ने विष्णुवजादेवः भद्रं निषेत्रैः पश्येदासजोः स्वास्वाः स्वास्थ्यः स्वास्थ्येष्टमे स्वास्थ्येः ओं शान्ति शान्ति शान्तिरस्तु। ओं नमस्ते गणपतेः प्रवृत्तमासेः अलङ्कर्तासेः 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 सर्वमासेः गन्धाद्वारार्थे समर्पयामि गन्धाद्वारानन्तरेः कुङ्कुमाचन्दनालेपनार्थेः कुङ्कुमं चन्दनं सर्वदा ओं सर्वज्ञाने पूजयामि ओं गणेशं पूजयामि ओं सुरकण्ठं कण्ठं पूजयामि ओं प्रशासनं पूजयामि ओं गृहं पूजयामि विघ्नहरं नेत्रं पूजयामि ओं सर्वगणगणं पूजयामि ओं वरदं पूजयामि अष्टोत्तरशतसहस्रगणन्दाय नमः विघ्नराजाय नमः गौरीपुत्राय नमः ओं गणेश्वराय नमः ओं स्कन्दग्रजाय नमः समाप्याय नमः सर्वभोग्याय नमः सन्दक्षाय नमः समध्यक्षाय नमः आदित्यप्रियाय नमः भक्तिर्ते नमः अमितप्रियाय नमः ओं आदिप्रियाय नमः ओं आद्याय नमः ओं शिवाय नमः ओं शुद्धाय नमः ओं बुद्धिप्रियाय नमः ओं शान्त्याय नमः ओं ब्रह्मचारिणे नमः ओं गजाननाय नमः ओं दैत्यमुद्राय नमः वरिष्ठाय नमः ओं भक्तविघ्नविनाशकाय नमः ओं एकदन्ताय नमः चतुर्भुजवे नमः जत्राय नमः ओं शुद्धाय नमः ओं लक्ष्मीनारायण नमः ओं सर्वकर्णाय नमः ओं वरहे नमः ओं ब्रह्मोत्तमाय नमः कालाय नमः ओं सुलोचने नमः ओं वाशपितराय नमः चण्डाय नमः ओं विराजिताय नमः ओं निरञ्जन्याय नमः ओं कल्मषाय नमः ओं सिद्ध्याय नमः ओं बुद्धाय नमः ओं पुस्तकाय नमः ओं वरदाय नमः ओं शासनाय नमः ओं सुपुण्ये नमः ओं निजप्रियाय नमः ओं पीतमयाय नमः ओं वजाय नमः सुधाकराय नमः ओं श्रीमतये नमः ओं जगन्याय नमः ओं धनाशिकाय नमः ओं चन्द्रचूडमनये नमः ओं स्वान्याय नमः ओं पापहरण्ये नमः ओं समाहिताय नमः ओं श्रीकराय नमः ओं भाग्यशाय नमः ओं सिद्धिदायकाय नमः ओं दुर्गाय नमः नवग्नमूर्तये नमः नवग्नमूर्तये नमः ओं स्वस्तिकाय नमः अन्तरेः महानैवेद्यार्थे ताम्बूलार्थे सुमोहास्तु। गायत्री मंत्र संप्रोक्षणार्थे कृष्णप्राणाय सत्रीकं नमः। गणपति भगवान् सुरताभ्य नमः मुखे परैः प्रकारप्रकारकातेः दक्षिणाते सस्यामेः अस्या द्रव्यामेः गणनमः गणपति भगवाने शिवोंकार ब्रह्मा विष्णु सदाशिव हरि गौरा ओम हर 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 महादेव एकानन चतुरानन पंचानन शासन करुणा नाराये कर्पूर मंगल निरांजन दीपूरका नमस्कारं समर्पयामि श्री वल्लीदेवसुब्रह्मण्य स्वामिये स्वर्णासनार्थे ध्यायन्तु अक्षरा अवर्णार्थे समर्पयामि अवर्ण अन्तरेः ध्यायन्तु पाठ्यो पाठ्यो समर्पयामि पाठ्यो पाठ्यो समर्पयामि मुखे आचमार्यार्थे समर्पयामि शुद्धवरकार्थे सन्नं धारयामि सुब्रह्मण्येश्वराय नमः देवृतषण्मुखाय नमः। अस्य श्रीरुद्रस्याः आगोर्सेः अनिष्टाब्चन्दः शङ्कर्षणमूर्तेः स्वरूपो यशवादित्याः परार्षः अग्निक्रान्तोः चरमेशताभिषेकनियोगः सकलस्याः श्रीरुद्रस्याः एकगायत्री छन्दावृत्त्यार्थे अभिषेकवियोगश्च अग्निमोद्धात्मकृष्णः रक्षरुद्राक्षमेतः शङ्खमे वयञ्चमे व्यञ्चमे लोकमञ्चमे कवञ्चमे सुपञ्चमे पुरञ्चमे विश्वाञ्चमे महश्चमे पुष्पञ्चमे यञ्चमे दीर्घात्माञ्चमे शयनञ्चमे सुतीञ्चमे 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 ॐ शाव्यायनेः स्वासन्ते विशुदास्यामेः ॐ धनिकृतव्यामेः ॐ शुक्रमासे तेजोऽसिः तेजोऽसि मचिन्द्रेण मित्रेण वसो सूर्यास्मिः अज्येनाभ्ये समयामिः मधुवातहृदायनेः मधुक्षान्तवः मधुविन्नमतोषिणिः मधुना स्नानाभ्ये समयामिः स्वाद्मस्वाद्नेः इन्द्रात्मैवायमेः कृष्णदेः कुमास्थानः फलोदकस्नानाभ्ये समयामिः या लवीर्यः अपदापुष्पदु कावेरी तुङ्गभद्र च श्री वल्लीदेव सेनापति सुब्रह्मण्येश्वर विद्या चरणार्घ्य सप्त ज्वलै सप्तयः नम नमस्ते रुद्रमन्नवत्तोदयशवे नमः। नमस्ता शिवं बभूते तनो शिवस्याय यतेर्द्रा शिवकाशिनेः तनया शान्तं शास्त्रशास्त्रवेः शिवं गृत्रात्रमत्यावोचततिवृत्तापुरुषः च अह च सर्वाङ्गमः त्रिवचोदनः ये चन्दो निक्षोः ते दृष्टानेः तदृष्टो मनायतिनः तम अस्तुः नीलाग्रीवाय सहस्राक्षाय पुरुषेः अधो ये सराश्रेः नमस्तुः भगवन् विश्वेश्वराय महादेवाय ब्रह्माणिः मातपितृदेवताभ्यो नमः। शङ्कराधरणाभ्ये समोऽस्तुः पितृदेवताभ्यो नमः। चरणाभ्यो सम्पूर्णाभ्यो ओम भक्तकटिं पूजयामि ओम भक्तनाभिं पूजयामि ओम सर्वविष्णुदुतिं पूजयामि ओम विष्णुवत्सं पूजयामि ओम विष्णुधर बहुं पूजयामि ओम नीलकण्ठं कण्ठं पूजयामि ओम पद्मपादशुभकं पूजयामि ओम श्रेष्ठं भवे ओम सुन्दरकलतं पूजयामि ओम वेदघोषं मन्त्रं पूजयामि ओम तिरुगुरुं पूजयामि ओम भस्मं शृङ्गार्थानि च पूजयामि। अष्टोत्तराय नमः ओम अष्टाय नमः ओम ब्रह्मणे नमः ओम पिङ्गलाय नमः ओम तिकधर्मे नमः ओम शिखवाहनाय नमः ओम विश्वजाय नमः ओम दिशनेत्राय नमः ओम शुद्धराय नमः ओम जन्याय नमः ओम ब्रह्मणे नमः ओम रुद्राय नमः ओम अट्टाय नमः ओम रुद्राय नमः ओम मत्ताय नमः ओम शकाय नमः ओम देवसेनपते नमः ओम प्रज्ञाय नमः ओम कपवे नमः ओम भक्तवत्सलाय नमः ओम आस्त्राय नमः ओम शुद्धराय नमः ओम कुमाराय नमः ओम कवचधारिण्ये नमः ओम सेनण्ये नमः ओम अज्ञर्मण्ये नमः ओम विश्वलिङ्गास्त्राय नमः ओम सरोजुदाय नमः ओम आहुताय नमः ओम भक्तात्मजाय नमः ओम कृष्णाय नमः ओम एकवर्णाय नमः ओम दिवर्णाय नमः ओम अग्निगर्भाय नमः ओम शिवाकराय नमः ओम बडवे नमः। ओष्टे नमः मुष्टये नमः ओं वस्ते नमः ओं गहनाय नमः ओं कपिल्याय नमः ओं शङ्करात्मजाय नमः वैष्णे नमः ओं धात्रे नमः ओं रोगाज्ञाय नमः ओं रोगनाशनाय नमः अनन्तमूर्तये नमः अनन्ताय नमः अनन्ते नमः ओं डम्बाय नमः ओं ब्रह्मणाय नमः पुरुषके नमः ओं कान्तिहाय नमः ओं प्राणायाय नमः प्राणायपराय नमः विद्रहात्रे नमः ओं शिखराय नमः विरक्त्याय नमः सुमण्याय नमः वेदवेद्याय नमः पुष्पदाय नमः ओं श्री वल्लीदेवसेनं सुब्रह्मण्यस्वामिने नमः नारायणपरिमलपत्रपुष्पार्थे अष्टोत्तरस्याः नमस्कं द्रव्याभिः रक्षितार्थे सर्वयाभिः क्रीडाक्षत्रेषु नमस्कारं यस्तु वल्ली रक्षितार्थवर्णार्थे नमस्कं द्रव्याभिः जूपराजाय नमः आदिफलं दीपराजीवं दर्शयामिः यदि धूपादीपनन्तरेः मङ्गलनीराञ्जनदीपोदकार्थे सर्वयामिः धूपादीपनन्तरेः ताम्बूलधर्मश्रमयामिः मुख्यः सर्वयामिः मुद्राभूषणार्थे सर्वयामिः सर्वं श्रीवल्लीदेवसेनाथे सुब्रह्मण्येश्वर दिव्यशरणारविन्दार्पितमस्तु। षण्मुखभवाय नमः दिव्यशरणारविन्द्यः पुरसा शिरसार्थे प्रार्थनापूर्वकार्थे नमस्कं द्रव्यामिः वल्लीदेव सुब्रह्मण्य स्वामी नमस्कं समर्पयामि। दक्षिणार्थे नूतनवस्त्रालङ्करणार्थे श्रीगुरुभ्यो नमः दक्षिणासहितताम्रार्थे मनस्पूर्वकासनासनं पूजामिः अक्षर अवर्णार्थे पूजा पुष्पं श्री आदित्यानुग्रहादिवताभ्यो नमः शुद्धोदकस्नानार्थे सुमुहूर्तास्तोः ॐ नमस्ते सर्वं विश्वेश्वराय महादेवाय त्र्यम्बकासुन्दरनाथे ॐ श्रीकरं च पवित्रं च रोगशोकनिवारकं लोकं वशं पुण्यं त्रैलोक्यं पावनं गुरुं इति आयन्तोः सुगन्धद्रव्यलेपनार्थे समर्पयामि कश्यपनर्माभ्यां यादेवेः सर्वमङ्गलमाङ्गल्ये सर्वार्थं कुङ्कुमाचन्द्रार्थे समर्पयामि अक्षतार्थे अवर्णार्थे आयनते पारायणं अक्षतावर्णार्थे समर्पयामि प्रार्थनापूर्वकार्थे ॐ सुगन्धपत्रपुष्पार्थे अक्षता अवर्णार्थे समर्पयामि धूपोदकाग्रापयामि धूपोदकलन्द्रदीपराजाय नमः। ॐ तत्पुरुषात्महे स्वयं प्रकाशाय धीमहि तन्नो दीपराज प्रचोदयात्। अखण्ड दीपराजाय नमः। आवाहिताः पदसोपानाधिपतिये गूढामयमट्ल भगवाने शुद्धोदका स्नानार्थे ॐ तत्पुरुषात्महे भद्राय धीमहि तन्नो नीलकण्ठतनयः प्रचोदयात्। श्रीधर्मशास्त्राय नमः। इति आयन्तोः शुद्धोदका स्नानार्थे इति आयन्तो शुद्धसैकशं त्रिनेत्रं पञ्चभक्तं ॐ गङ्गाधरं दशभुजं सर्वाभारणभूषणं नीलाक्षरीं शशङ्कानाविघ्नोभवितीनाहं व्याघ्रचर्मोत्रयश्च वृण्यप्रतिम् ॐ आख्यायते स्वास्ते विशताष्टयामेः ॐ धरिगुणस्तुयामेः ॐ शुक्रवासे तेजोसे तेजोतेः वचिन्द्रेण पवित्रेण वसो सूर्यास्मे अज्येनार्थे समर्पयामि ॐ मधुवाधारुतायते मधुक्सान्तमः मधुविन्नोतोश्रेः मधुनार्थे फलोदकस्नानार्थे समर्पयामि या प्रवीर्यः अबलपुष्पाणि पुष्पाणि श्रीधर्मशास्त्राय नमः। व्याघ्रवाहनाय नमः। इति गोशिरार्थे यदा संशिष्टो मम प्रक्षान्तोः अग्निदेवाश्रितः हृदयोः अग्नियोतिमयः अत्यन्तं ब्रह्माणेः वयमे प्राणस्या प्राणोदयोमयः अत्यन्तं ब्रह्माणेः सूर्यमे चक्षुर्दाः हृदयोतिमयः पृथिव्यन्तं ब्रह्माणेः चन्द्रमे मनस्सः मनोदयोतिमयः अत्यन्तं ब्रह्माणेः अगुरुभ्यन्तं ब्रह्माणेः इन्द्रविलस्तावलं हृदयोतिमयः अत्यन्तं ब्रह्माणेः पर्जन्यं हृदयं ब्रह्माणेः ईशन्यं योषितः मन्युर्देवदेवयः अत्यन्तं ब्रह्माणेः ॐ आत्मात्मानिस्थाः हृदयदेवयः अत्यन्तं ब्रह्माणेः पुनरात्माभ्यास्योः रागात्प्रणस्योः वैष्णोदिवाब्देष्टोगोपस्याः अस्य श्रेष्ठस्य वस्त्रस्य महामन्त्रस्य अभिषेकं धर्मशास्त्रासोमेनलो अभिषेकं। ఆవు పాలు తెచ్చాము అయ్యప్ప నీకు పాలాభిషేకమయ్యా అయ్యప్ప శాస్తా సన్నిధిలో అభిషేకం ధర్మశాస్త్రా కోవెలలో అభిషేకం ఎవ్వరికయ్యా పాలాభిషేకం శాస్తాకయ్యా ధర్మశాస్త్రా కోవెలలో అభిషేకం శాస్తా సన్నిధిలో అభిషేకం ధర్మశాస్త్రా కోవెలలో అభిషేకం పుట్టతేనే తెచ్చాము అయ్యప్ప నీకు అభిషేకమయ్యా అయ్యప్ప सर्वे सर्वे सदाशिव सदाशिवाय श्री नमः श्री धर्मशास्त्राय नमः गूढोपचारार्थे स्नानार्थे नमः द्रव्याभिः नारिकेलार्थे कृष्ण गोदावर्यो नर्मदे सिंधु कावेरी तुंगभद्र च कृष्णवेणी च श्री धर्मशास्त्र पूर्ण पुष्कलांब समेत हरिहरपुत्र अय्यप्प स्वामी देवता दिव्या चरणाविद्या शब्द जुलै सप्ता समुद्रै जुलै स्नानार्थे नमस्करोमि च समर्पयामि तेङ्कानीराभिषेक प्रियने सर्वे सदाशिवाय స్వామి కూర్చోను. శ్రీమన్మహాదేవాయ చ స్వామి శర్త పరిధి శాస్త్రకాద్రి కాలాగ్ని రుద్రాయ విరగంటాయ మృత్యుంజయాయ మృత్యుంజయాయ శివాయ శ్రీమన్మహాదేవాభ్యో నమః శ్రీ ధర్మశాస్త్రాయ నమః సత్కార మోరకాతే సుమూర్తస్తు యదేహ అది మళ్ళీ ఓం నమాయ నమో నమః నమో ఋషికేశభ్య కేశవ నమః స్పూన్ తీ స్వామి అలాగెళ్ళి నేను అమ్మా నాన్న పిల్లలకు వద్దాం బల యాడియా అయ్యప్ప స్వామి అయ్యప్ప అయ్యప్ప శరణమప్ప అయ్యప్ప భరణమప్ప అయ్యప్ప బంధుమప్ప గురునాథ అయ్యప్ప స్వామియే భరణమప్ప స్వరూప అయ్యప్ప ఓం గురునాథ అయ్యప్ప సద్గురునాథ అయ్యప్ప శరణం స్వామియే అయ్యప్పో స్వామియే అయ్యప్పో స్వామి శరణం అయ్యప్ప శరణం శరణమప్ప బంధుమప్ప కాపాడవప్ప స్వామియే అయ్యప్పో కాపాడప్ప స్వామియే భగవాన్ శరణం భగవాన్ శరణం భగవతి శరణం దేవం శరణం దేవి శరణం దేవం శరణం దేవి శరణం అయ్యప్ప హర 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 మహాదేవా సదా శివా సదా మహాదేవా సదా శివా బాబు కనిపిస్తుంది. హర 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 మహాదేవా హర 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 మహాదేవా శివ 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 నమ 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 రూపజే నమ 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 గల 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 లింగాభే శివా మహాదేవా సదా శివా మహాదేవా నమ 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 రూపజే నమ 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 రూపజే నమ నమ మహాదేవా బం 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 పశుపతి బం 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 పశు ఉమాపతే గురునాథ ఉమాపతే మహాదేవా సదా శివా మహాదేవా శివ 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 సదా శివా శివ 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 సదా శివా పశుపతి బం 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 పశుపతి బం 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 హర హర. शिव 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 सदा शिवा शिव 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 स्वामिये। उमामहेश्वर कुमार गुरवे उडुपि सुब्रह्मण्यम हर भक्त जन सुब्रह्मण्यम हर भक्त जन प्रिय उमामहेश्वर कुमार गुरवे उडुपि सुब्रह्मण्यम हर भक्त जन प्रिय पंकजलोचन बाल दत्तञ्च मे विश्वाञ्च मे महञ्च मे विश्वञ्च मे लयञ्च मे दीर्घास्वाञ्च मे शरञ्च मे सुञ्च मे श्रावञ्च मे ज्योतिञ्च मे प्राणञ्च मे मनञ्च मे वेणञ्च मे शिषञ्च मे चित्ताञ्च मे अनिञ्च मे विशिञ्च मे मनिञ्च मे विष्णुञ्च मे श्रोत्राञ्च मे दक्षिञ्च मे वरञ्च मे भुजञ्च मे साहञ्च मे अयुञ्च मे जलञ्च मे आत्माञ्च मे करुणाञ्च मे कृञ्च मे विषाञ्च मे शृणाञ्च मे ज्येष्ठाञ्च मातृञ्च मे अन्यञ्च मे वृञ्च मे शिवञ्च मे वञ्च मे वृञ्च मे वर्तिञ्च मे अस्तिञ्च मे दिञ्च मे वृद्धाञ्च वृद्धिञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे जगञ्च मे दलञ्च मे अस्तिञ्च मे क्रीडाञ्च मे मध्याञ्च वृत्तिञ्च मे सुप्ताञ्च वृत्तिञ्च मे विताञ्च मे ध्याञ्च मे भूताञ्च विषञ्च मे वशाञ्च वृत्तिञ्च मे वृद्धिञ्च वृत्तिञ्च मे सुप्ताञ्च मित्राञ्च मे शरञ्च मे स्त्रिञ्च मे ज्ञात्राञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे पुष्पाञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे वृतञ्च मे स्त्रिञ्च मे मधुञ्च स्त्रिञ्च मे स्त्रिञ्च मे कृष्णाञ्च मे स्त्रिञ्च मे चैत्राञ्च मधुञ्च मे त्रयञ्च मे रयञ्च स्त्रिञ्च मे प्रपञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे प्रगोत्माञ्च स्त्रिञ्च मे श्रियञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे श्रावञ्च मे आत्माञ्च मृतकाञ्च मे स्त्रिञ्च मे रञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे विषञ्च मे स्त्रिञ्च मे शरञ्च मे स्त्रिञ्च मे स्त्रिञ्च मे शान्ति शान्तिरस्तु। श्रीधर्मशास्त्राय नमः। ॐ अग्ने नमस्मः वायोर्नमस्मादेः भस्मासनहोमोदेः भस्मं सर्वं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं प्रवारवन्दनाभ्योः मृत्योर्मुक्षो यमामृतात्। ॐ शं च मे वयं च मे प्रियं च मे लोकमं च मे कामं च मे सोमं च मे भद्रं च मे श्रियं च मे जगं च मे दत्तं च मे विश्वां च मे महं च मे प्रशमं च मे दयं च मे दीक्षं च मे च मे ऋतं च मे च मे च मे तथा च मे च मे गर्भं च मे च मे च मे रविं च मे च मे महं च मे च मे च मे ऋषं च मे च मे च मे रं च मे च मे ओष्ठां च मे च मे च मे हरं च मे च मे कृतं धनयुक्तं वानयुक्तं एकानेः समुद्रस्य गुहायवेः एते सुवर्णाभिषेकं च अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यस्यापक्षाते च पार्वतीः अन्नपूर्णेश्वरावाय आसुर्प्रजावेः सुगन्धपुष्पपुत्राते। ॐ एकाञ्च मे दशञ्च मे पञ्चमे मे षष्ठमे मे सप्तञ्च मे नवञ्च मे एकादशञ्च मे त्रयोदशञ्च मे पञ्चदशञ्च मे सप्तदशञ्च मे नवदशञ्च मे एकादशञ्च मे त्रयोदशञ्च मे पञ्चदशञ्च मे सप्तदशञ्च मे पञ्चदशञ्च मे एकादशञ्च मे त्रयोदशञ्च मे अष्टाञ्च मे पञ्चदशञ्च मे षोडशञ्च मे सप्तञ्च मे ॐ गणपूजामे ॐ गजं गोपूजामे ॐ गणपतिं पूजामे ॐ वज्रनाभि पूजामे ॐ अपुष्पं पूजामे ॐ पुष्पं पूजामे ॐ पुष्पं पूजामे ॐ तनो पूजामे ॐ मणिकण्ठं कण्ठं पूजामे ॐ विष्णुस्कन्दं पूजामे ॐ पूजामे यः ॐ महाशास्त्रे नमः ॐ शिवशास्त्रे नमः महास्ताय नमः लोकात्रे नमः लोकात्रे नमः लोकात्रे नमः ब्रह्मणाय नमः ब्रह्मणाय नमः ॐ धर्मणे नमः ॐ नमः मणिकाय नमः धर्मजने नमः महाविजने नमः वार्ताय नमः जगदीश्वराय नमः लोकाध्यक्षाय नमः लोककन्याय नमः ॐ श्रीमते नमः ॐ नमः ॐ शिवाय नमः ॐ गजारुडाय नमः अहिरुडाय नमः महेश्वराय नमः शास्त्राय नमः अनन्ताय नमः अनष्टाय नमः अनष्टाय नमः वीराय नमः। मणिकण्ठाय नमः मणिकण्ठाय नमः मणिकण्ठाय नमः मणिकण्ठाय తెలిసి తెలియక చేసినటువంటి సకల పుప్పులు నుంచి హరిహర అయ్యప్ప స్వామి వారి పాదార విందంలో శరణం శరణం శరణమయ్యప్ప స్వామి. హరిహరాస్తనే జ్యోతి స్వరూపనే ఆపద్బంధవనే స్వామియే ఓం శ్రీ స్వామియే. स्वामी शरणं अय्यप्पा शरणं अय्यप्पा शरणं स्वामी शरणं अय्यप्पा शरणं स्वामी शरणं अय्यप्पा शरणं स्वामी शरणं स्वामी शरणं स्वामी शरणप्पा अय्यप्पा కాపాడవప్పా అయ్యప్ప కరుణించప్పా అయ్యప్ప దీనదయాళ అయ్యప్ప శరణం అయ్యప్ప శరణం స్వామి శరణం స్వామియే అయ్యప్పో అయ్యప్పో స్వామియే స్వామియప్ప అయ్యప్ప స్వామియే అయ్యప్పో అయ్యప్పో స్వామియే స్వామి శరణం అయ్యప్ప శరణం అయ్యప్ప శరణం స్వామి శరణం భగవాన్ శరణం భగవతి శరణం భగవాన్ శరణం భగవతి శరణం దేవన్ శరణం దేవి శరణం దేవన్ శరణం దేవి శరణం స్వామి శరణం అయ్యప్ప శరణం స్వామి శరణం అయ్యప్ప శరణం స్వామియే అయ్యప్పో అయ్యప్పో స్వామియే స్వామియప్ప అయ్యప్ప శరణమప్ప అయ్యప్ప స్వామి శరణం శరణం భగవతి శరణం దేవన్ శరణం దేవి శరణం దేవన్ శరణం దేవి శరణం భగవానే భగవతియే భగవానే భగవతియే దేవనే శరణం అయ్యప్ప శరణం అయ్యప్ప శరణం స్వామి శరణం స్వామియే అయ్యప్పో అయ్యప్పో స్వామియే భగవానే భగవతియే దేవనే దేవియే రక్షణే శక్తియే స్వామియే అయ్యప్పో అయ్యప్పో స్వామియే பூணாம் திருவடி ஞானாம் திருவடி ஞான் திருவடி தயகலமே தேவா சரணம் ஸ்ரீ நாதா சரணம் விபூதநாதா பம்பை வாசனையா ஆறாம் திருவடி தயகலமே ஏழாம் திருவடி தயகலமே எட்டாம் திருவடி ஒன்பதாம் திருவடி பத்தாம் திருவடி தயகலமே தேவா சரணம் ஸ்ரீ சபரீஷா நாதா சரணம் ஸ்ரீ பூதநாதா பம்பை வாசனையா பாபசமாரணையா திருவடி தயகலமே கருணாம் திருவடி தயகலமே பரமூடாம் திருவடி பதினானாம் திருவடி ஹரிஹந்தாம் திருவடி தயகலமே தேவா சரணம் ஸ்ரீ சபரீஷா ராதா சரணம் ஸ்ரீ ஊதராதா அம்பை வாசனையா பாவநாரயா பரிஹாரம் திருவடி தயகலமே பதியேழாம் திருவடி தயகலமே பொன்னாம் திருவடி பொன்னாம் திருவடி பதினெட்டாம்படி தயகலமே தேவா சரணம் ஸ்ரீ சபரீஷா நாதா சரணம் ஸ்ரீ பூதநாதா அம்பை வாசனையா பாபசநாரணையா சுவாமியப்பா சரணமப்பா தேவப்பா நிச்சப்பா படப்பா வேதிக்கோ தள்ளி விடிவே தள்ளி விடிவே குருவே குருநாதா ஸ்ரீ குருநாதா கோபி சுரூபா ஆத்மாந்தவ Ayya. स्वामी शरणं स्वामी शरणं अय्यप्प शरणं स्वामी अय्यप्पो अप्प अप्प शरणमप्प बन्धुमप्प करुणिंचप्प कापाडप्प निवेदिक्ಕು ತಲ್ಲಿವಿ ನೀವೇ ತಂದ್ರಿವಿ ನೀವೇ ಗುರುವನ್ ಗುರುವೇ ಗುರುನಾಥ ಶ್ರೀ ಗುರುನಾಥ ಜ್ಯೋತಿ ಸ್ವರೂಪ ಆಪಾದಾಂಧವ ಅನಾಥರಕ್ಷಕ ಸ್ವಾಮಿಯೇ ಅಯ್ಯಪ್ಪೋ ಭಗವಾನೇ ದೇವನೇ ಸ್ವಾಮಿಯೇ. ಓಂ ಶ್ರೀ ಲೋಕವೀರಂ ಮಹಾಪೂಜ್ಯಂ ಸರ್ವರಕ್ಷಾಕರಂ ಪಾರ್ವತೀ ಹೃದಯಾನಂದಂ ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ವಿಪ್ರಪೂಜ್ಯಂ ವಿಶ್ವವಂದ್ಯಂ ವಿಷ್ಣುಮೂರ್ತಿಂ ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಸರ್ವವಿಘ್ನೋಹರಂ ದೇವಂ ಶಿವಶರಣಂ ನಮಾಮಿ ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಅಸ್ಮದ್ವೇಶ್ವರಂ ದೇವಂ ಅಸ್ಮದ್ವಿನಾಶಕರಂ ಪ್ರಾರ್ಥನಿಷ್ಠಾಚಾರಂ ಶಾಸ್ತಾರಂ ನಮಾಮಿ ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಕೇಶವಂಶತಿಲಕಂ ದೇವಿ ಪಂಚರತ್ನಾಖ್ಯ ವೇದಸ್ಯೋನ್ಯಂ ಶ್ಲೋಕಂ ಪಠೇರಃ ತಸ್ಯ ಪ್ರಸನ್ನೋ ಭಗವಾನ್ ಶಾಸ್ತಾದಿಮಾನಸೇ ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಓಂ ಶ್ರೀ ಭೂತನಾಥ ಸದಾನಂದ ಸರ್ವಭೂತಾಯ ರಕ್ಷ ರಕ್ಷ ಮಹಾಬಾಹು ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಓಂ ಶ್ರೀ ಭೂತನಾಥ ಸದಾನಂದ ಸರ್ವಭೂತಾಯ ರಕ್ಷ ರಕ್ಷ ಮಹಾಬಾಹು ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಓಂ ಶ್ರೀ ಭೂತನಾಥ ಸದಾನಂದ ಸರ್ವಭೂತಾಯ ರಕ್ಷ ರಕ್ಷ ಮಹಾಬಾಹು ಸ್ವಾಮಿಯೇ ಶರಣಮಯ್ಯಪ್ಪ. ಪೂಜ್ಯಂ जनाधिपायुमये धीमहि तन्नो लम्बोदर प्रचोदयात् ॐ तत्पुरुषात्महे चक्रतुण्डाय धीमहि तन्नो नन्द्यः प्रचोदयात् ॐ तत्पुरुषात्महे महासेनाय धीमहि तन्नो शरणं प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेवी च विद्महे तन्नो महालक्ष्मी प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात् ॐ तत्पुरुषात्महे महादेवाय धीमहि तन्नो प्रचोदयात् ॐ तत्पुरुषात्महे पौत्राय धीमहि तन्नो नीलकण्ठतनय प्रचोदयात् सुवर्णवन्तपुष्पाते नमः समर्पयामि स्वामिये। आत्मशिवात्मकातेः यानि कानि च पापानि जन्मान्तकृतानि च तानि तानि पापं पापकर्माणाः पापात् पापासंभवाः त्राहि मां कृपाय देवाः शरणगतवत्सलाः अन्यथा शरणं नास्ति त्वमेव शरणं नास्ति त्वमेव रक्ष्येण पृष्ठपापायात् रक्षतुमतेः रक्ष रक्षाधिपतेश्वर श्रीकण्ठमहागुरुं वल्ली देवसेनाशुमाण्डेश्वरं नमः। श्रीधर्मशास्त्र पूर्णपुष्कलामसमेत दिव्यचरणारविन्द्यात्मकुमारपूर्वकार्ते प्रार्थनापूर्वकार्ते तृप्यामहे अक्षदा देववन्दनाते तृप्यामहे स्वामी।